श्रीगुरुभ्यो नमः। वन्दे वेदान्तदेशिकं। श्रीगोदास्तुतौ 27तमश्लोकः। अस्मिन् श्लोके गोदायाः मातृवात्सल्यं स्तौति कविः। जगत्पति रङ्गेश्वरः, तस्य अर्धाङ्गिनी जाता अधुना गोदा। यदा यदा हि धर्मस्य इत्युक्तरीत्या यदा यदा लोके आततायिनाम् आतङ्कः वर्धते, साधवः प्रताडिताः प्रपीडिताश्च भवन्ति, भगवान् स्वयम् अवतरति, दुष्टान् दण्डयति इति साक्षात् भगवद्वचनमिदम्। अतः सः लोकानां स्थितिकारः दुष्टं न क्षमते। एतदस्ति दुष्टानां प्रवृत्तिः, तेषां विषये पुरुषोत्तमस्य प्रक्रिया च। किञ्च अज्ञानवशादपि सामान्यजनाः ये भवन्ति अपराधं कुर्वन्त्येव। अवश्यम् अयमपि सामान्यः दण्ड्यकोटौ अन्तर्भवत्येव कथञ्चित्। किञ्च मातृवात्सल्येन जननी कृपया तादृशं पुत्रं रक्षति इति अत्र सारः। आदौ श्लोकः इत्थम्। जातापराधमपि मामनुकम्प्य गोदे, गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः, वात्सल्यनिर्भरतया जननी कुमारं स्तन्येन वर्धयति दष्टपयोधरापि। अन्वयस्तावत् गोदे त्वं जातापराधिनि माम् अनुकम्प्य गोप्त्री असि यदि इदं भवत्याः युक्तं, जननी कुमारं दष्टपयोधरापि वात्सल्यनिर्भरतया स्तन्येन वर्धयति। प्रतिपदार्थः गोदे, हे गोदे, त्वं भवति जातापराधिनि माम्। जातः अपराधः यस्मात् तं तादृशं माम् अनुकम्प्य करुणां प्रदर्श्य। अत्र अवधेयं कृतापराध इति न शब्दः, जातापराध इति प्रयोगः। अर्थात् अयम् अपराधः यन्मया विहितः सः उद्देश्यपूर्वकम् अपराध एव करणीयः इति कृतमिति न। अयं तादृश अपराधो न, प्रत्युत जातः, कथञ्चित् जातः, अनवधानवशाद्वा अज्ञानवशाद्वा मया कृतः अपराधः इति पदस्य प्रयोगेपि कश्चन सूक्ष्मार्थः गोपितः। गोप्त्री असि यदि त्वं मां रक्षति इति विषयः। गोप्त्री असि यदि इदम् अयं विषयः भवती मां रक्षति इत्ययं विषयः भवत्याः युक्तं, तत्स्वभावतुल्यमेव खलु, तत्स्वभावसदृशमेव खलु। यतोहि जननी या जन्मदात्री भवति, जननी कुमारं स्वपुत्रं दष्टपयोधरापि, दष्टः स्तनभागः यस्याः सा दष्टपयोधरा, सा तथापि वत्सस्य भावः वात्सल्यं मातृप्रेम इति, निर्भरतया वात्सल्यनिर्भरतया अत्यन्त अपरिमितवात्सल्येन स्तन्येन स्वस्थन्येन दष्टापि, स्तनस्य इदं स्तन्यं भवति, अर्थात् दुग्धम् अथवा पयः, सा तेन वर्धयति, पोषयति। तात्पर्यम् अज्ञानेन अनवधानेन वा जाताः अनेकाः अपराधाः मत्तः, मां तादृशम् अपराधिनं मां करुणया भवति यदि रक्षणं करोति, तत्र तु तव स्वभावसदृशमेव इति। यतोहि शिशुः यदा स्तन्यपानावसरे मातुः स्तनभागं स्वदंष्ट्रैः दशति, तथापि माता तं स्तनन्धयं स्तन्यं पाययित्वैव वर्धयति खलु। तत्र मातुः अनुपमान अत्यन्त पुत्रवात्सल्यमेकमेव कारणं भवति इति अग्रिमः श्लोकः अग्रिमे भागे चर्च्यते।
निगमान्तमहादेशिकाय नमः। जातापराधमपि मामनुकम्प्य गोदे गोप्त्री यदि त्वमसि युक्तमिदं भवत्याः वात्सल्यनिर्भरतया जननी कुमारं स्तन्येन वर्धयति दष्टपयोधरापि।